श्री पंचमुखी हनुमान हृदय स्तोत्रम्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापः। सीतासन्तोषकरण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनुद्भव। नमः सुग्रीवसचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखेक्षण। सर्वदेवसुसंसेव्य मुनिसङ्घनमस्कृतः। अर्जुनध्वजसंवास कृष्णार्जुनसुपूजित। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रवर्तक। ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायक। भक्तकल्पमहाभुज भूतबेतालनाशक। दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वतीगर्भसम्भव। नमः पम्पावनचर ऋष्यमूककृतालय। धान्यमाली सापहर कालनेमिनिबर्हण। सुवरचला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीयगुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं। हृदये पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं यैमं मन्त्रं जपति मानवः। स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्व शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापः। सीतासन्तोषकरण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय। नमो रावणनाशाय। इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनोद्भव नमः सुग्रीवसचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखेक्षण। सर्वदेव सुसंसेव्य मुनिसङ्घ नमस्कृतः अर्जुनध्वज संवास कृष्णार्जुन सुपूजित। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रवर्तक ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायक। भक्तकल्पमहाभुज भूतबेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वतीगर्भसम्भव नमः पम्पावनचर ऋष्यमूककृतालय। धान्यमाली सापहर कालनेमिनिबर्हण सुवरचला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीयगुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदये पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं यैमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्व शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापह सीतासन्तोषकरण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनोद्भव नमः सुग्रीवसचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखेक्षण। सर्वदेव सुसंसेव्य मुनिसङ्घ नमस्कृतः अर्जुनध्वज संवास कृष्णार्जुन सुपूजित। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रवर्तक ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायक। भक्तकल्पमहाभुज भूतबेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वतीगर्भसम्भव। नमः पम्पावनचर ऋष्यमूककृतालय। धान्यमाली सापहर कालनेमिनिबर्हण। सुवरचला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीय गुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं। हृदये पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं यैमं मन्त्रं जपति मानवः। स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्व शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापह। सीतासन्तोषकरण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक। नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशक। नमो कैलासनिलय मलयाचलसंश्रय। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनुद्भव। नमः सुग्रीवसचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखेक्षण। सर्वदेवसुसंसेव्य मुनिसङ्घनमस्कृतः। अर्जुनध्वजसंवास कृष्णार्जुनसुपूजित। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रवर्तक। ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायक। भक्तकल्पमहाभुज भूतबेतालनाशक। दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वतीगर्भसम्भव। नमः पम्पावनचर ऋष्यमूककृतालय। धान्यमाली सापहर कालनेमिनिबर्हण। सुवरचला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीय गुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं। हृदये पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं यैमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्व शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापह। सीतासन्तोषकरण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक। नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशक। नमो कैलासनिलय मलयाचलसंश्रय। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनुद्भव। नमः सुग्रीवसचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखेक्षण। सर्वदेवसुसंसेव्य मुनिसङ्घनमस्कृतः। अर्जुनध्वजसंवास कृष्णार्जुनसुपूजित। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रवर्तक। ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायक। भक्तकल्पमहाभुज भूतबेतालनाशक। दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वतीगर्भसम्भव। नमः पम्पावनचर ऋष्यमूककृतालय। धान्यमाली सापहर कालनेमिनिबर्हण। सुवरचला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीयगुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं। हृदये पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं यैमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्व शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापह। सीतासन्तोषकरण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक। नमस्ते ब्रह्मरूपाय। शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनोद्भव नमः सुग्रीवसचिव सीतासन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखेक्षण सर्वदेवसुसंसेव्य मुनिसङ्घ नमस्कृतः अर्जुनध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थकाममोक्षाख्य पुरुषार्थप्रवर्तक ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायक भक्तकल्पमहाभुज भूतबेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वतीगर्भसम्भव नमः पम्पावनचर ऋष्यमूककृतालय धान्यमाली सापहर कालनेमिनिबर्हण सुवरचला प्राणनाथ रामचन्द्रपरायण नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदये पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं यैमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम् इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्व शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं सताननमदापह सीतासन्तोषकरण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनोद्भव नमः सुग्रीवसचिव सीतासन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखेक्षण सर्वदेवसुसंसेव्य मुनिसङ्घ नमस्कृतः अर्जुनध्वज संवास कृष्णार्जुनसुपूजित। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रवर्तक ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायक। भक्तकल्पमहाभुज भूतबेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वतीगर्भसम्भव नमः पम्पावनचर ऋष्यमूककृतालय। धान्यमाली सापहर कालनेमिनिबर्हण सुवरचला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीयगुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदये पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं यैमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्व शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापह सीतासन्तोषकरण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो। नमो वायुतनुद्भव नमः सुग्रीवसचिव सीतासन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखेक्षण सर्वदेवसुसंसेव्य मुनिसङ्घनमस्कृतः अर्जुनध्वजसंवास कृष्णार्जुनसुपूजित। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रवर्तक ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायक। भक्तकल्पमहाभुज भूतबेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वतीगर्भसम्भव नमः पम्पावनचर ऋष्यमूककृतालय। धान्यमाली सापहर कालनेमिनिबर्हण सुवरचला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीयगुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदये पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं यैमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्व शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापह। सीतासन्तोषकरण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक। नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनोद्भव। नमः सुग्रीवसचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखेक्षण। सर्वदेवसुसंसेव्य मुनिसङ्घनमस्कृतः। अर्जुनध्वजसंवास कृष्णार्जुनसुपूजित। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रवर्तक। ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायक। भक्तकल्पमहाभुज भूतबेतालनाशक। दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वतीगर्भसम्भव। नमः पम्पावनचर ऋष्यमूककृतालय। धान्यमाली सापहर कालनेमिनिबर्हण। सुवरचला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीयगुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदये पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं यैमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्व शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापह सीतासन्तोषकरण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनोद्भव नमः सुग्रीवसचिव सीतासन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः छायाग्रहहर नमो वरसौम्यमुखेक्षण सर्वदेवसुसंसेव्य मुनिसङ्घनमस्कृतः अर्जुनध्वजसंवास कृष्णार्जुनसुपूजित धर्मार्थकाममोक्षाख्य पुरुषार्थप्रवर्तक ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायक भक्तकल्पमहाभुज भूतबेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वतीगर्भसम्भव नमः पम्पावनचर ऋष्यमूककृतालय धान्यमाली सापहर कालनेमिनिबर्हण सुवरचला प्राणनाथ रामचन्द्रपरायण नमो वर्गस्वरूपाय वर्णनीयगुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदये पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं यैमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम् इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्व शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं सताननमदापह सीतासन्तोषकरण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनोद्भव नमः सुग्रीवसचिव सीतासन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रह हर नमो वरसौम्यमुखेक्षण। सर्वदेव सुसंसेव्य मुनिसंघ नमस्कृतः। अर्जुनध्वज संवास कृष्णार्जुन सुपूजित। धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक। ब्रह्मास्त्र बन्द्य भगवन् आहतासुरनायक। भक्तकल्प महाभुज भूत बेतालनाशक। दुष्टग्रह हरानन्त वासुदेव नमोऽस्तु ते। श्रीराम कार्ये चतुर पार्वती गर्भसंभव। नमः पम्पावनचर ऋष्यमूककृतालय। धान्यमाली सापहर कालनेमिनिबर्हण। सुवरचला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीय गुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं। हृदये पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं यैमं मन्त्रं जपति मानवः। स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्व शिष्यवात्सल्यकारणात्।